कथं विद्यामहं योगिन् त्वाम् सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया कथं विद्याम् अहं योगिन् त्वाम् सदा परिचिन्तयन् केशु केशु च भावेशु चिन्त्यः असि भगवन् मया कथं विद्या महे योगिन् कथं विद्या महे योगिन् सदा परिचिन्तयन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया चिन्त्योऽसि भगवन्मया, चिंद्योसी भगवन्मया कथं विद्यामहै योगिस्त्वां सदा परिचिन्तयन् कथं विद्यामहै योगीं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया कथं विद्यामहै योगिं स्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया कथं विद्यामहै योगिं स्त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्यसि भगवन्मया